कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्री गुरुभ्यो नमः। वन्दे संस्कृतमातरं। नमः सर्वेभ्यः। मन्दं मन्दं पठामः, अनन्तरम् अद्यतनचूर्णिकाम्। श्री महावीरवैभवम् अथवा श्री रघुवीरगद्यम्। जयत्याश्रितसन्त्रासध्वान्तविध्वंसनोदयः प्रभावान् सीतया देव्या परमव्योमभास्करः जय जय महावीर महाधीर धौरेय देवासुर समर समय समुदित निखिल निर्जर निर्धारित निरवधिक माहात्म्य दशवदन दमित दैवत परिषदभ्यर्थित दाशरथि भाव दिनकर कुल कमल दिवाकर दिविशदधिपति रण सहचरण चतुर दशरथ चरमर्ण विमोचन कोसलसुता कुमार भाव कंचुकित कारणाकार कौमार केलि गोपायित कौशिकाध्वर रणाध्वर धुर्य भव्य दिव्यास्त्र बृंदवंदित प्रणत जन विमत विमथन दुर्ललित दोर्ललित तनुतर विशिख विताडन विघटित विशरारु शरारु ताटका ताटकेय जड किरण शकल धर जटिल नटपति मकुट तट नटन पटु विबुध सरिदति बहुल मधुगलन ललित पद नलिन रज उपमृदित निज वृजिन जहदुपल तनु रुचिर परम मुनिवर युवति नुत कुशिक सुत कथित विदित नव विविध कथा मैथिल नगर सुलोचनालोचन चकोर चंद्र खंड परशुकोदंड प्रकांड खंडन शौंड भुजदंड चंडकर किरण मंडल बोधित पुंडरीक वन रुचि लुंटाकलोचन मोचित जनक हृदय शंकातंक परिहृत निखिल नरपति वरण जनक दुहितृ कुच तट विहरण समुचित करतल शतकोटि शतगुण कठिन परशुधर मुनिवर कर धृत दुरवन मतम निज धनुराकर्षण प्रकाशित पारमेष्ठ्य। अद्य बालकाण्डस्य अन्तिमे घट्टे अन्तिमं तथा अत्यंत रोचकम् अपि तादृश घट्टे स्मः। अत्र राम वर्सेस् राम, राघव राम भार्गव राम एतयोः परस्पर सम्मुखीकरणं किम् अनन्तरं किं भवति भविष्यति इति पश्यामः। तत्पूर्वं परशुरामस्य विषये किञ्चित् उक्त्वा अनन्तरं एतां चूर्णिकां पाठयामि। परशुरामः विष्णोः दशावतारेषु षष्ठः अवतारः। जामदग्न्यः, भार्गवरामः, वीररामः इत्येतानि नामानि सन्ति एतस्य। अनन्तरं सप्त चिरजीविनः अश्वत्थामा बलिर्व्यासो हनुमाश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः इति सप्त चिरजीविनां नामानि वयं सामान्यतः दीपावली पर्वणि तदा
पूर्वम् अस्माकं गृहे एतद् उक्त्वा तद् तैलाभ्यञ्जनं कारयन्ति स्म। सप्त चिरजीविषु अन्यतमः परशुरामः। राम इति तस्य नाम। इदानीं परशु तस्य तपसा उग्रेण तपसा तुष्टः शिवः तस्मै परशु इति आयुधं तस्मै दत्तवान्, अनुगृहीतवान्। तदारभ्य एषः परशुरामः इत्येव ख्यातः। एषः महाभारतेऽपि तस्य नाम उल्लिखितः अस्ति। एषः भीष्मपितामहस्य, आचार्य द्रोणस्य, अनन्तरम् अङ्गराजकर्णस्य धनुर्विद्या गुरुः। यतः एषः धनुर्विद्या पारङ्गतः। अनन्तरम् अत्र एका कथा अस्ति। अत्र वैष्णवधनुर्भङ्गः एतस्यां चूर्णिकायां तद्दिने उक्तवती, विश्वकर्मणा, देवशिल्पिः विश्वकर्मा, तेन धनुद्वयं निर्मितम्, एकः शिवधनुः, अपरः वैष्णवधनुः इति। शिवधनोः तद् पूर्वतन कथा देवराता इति महाराजाय दत्तवन्तः। तदारभ्य जनकस्य आस्थाने आसीत्। वैष्णवधनुः ऋचीकमहर्षये दत्तं। ऋचीकः परशुरामस्य पितामहः। ऋचीकस्य पुत्रः जमदग्निः तस्य समीपे आसीत्। स तु अत्यन्त परमतपस्वी। जमदग्निः रेणुका परशुरामस्य मातापितरौ। ब्रह्मज्ञाने एव सः निरतः आसीत्। एतत् वैष्णवधनुः परशुरामस्य समीपे आसीत्। पितुरनन्तरं तस्य समीपे आगतम्। तस्य खण्डनं करोति एषः। परशुरामस्य कथा अत्यन्त रोचककथा अस्ति। सः अपि विष्णोः अवतारः इति उक्तवती। किन्तु परशुरामस्य कथां यदा पठामः तत्र रोषः एव अधिकः दृश्यते। रोषराम इत्येव एतस्य पदवी, टैटल्। किन्तु तर्हि अस्माकं मनसि एतदपि भवति, किं रोषः अपि अवतारस्य कार्ये एतदपि आवश्यकं वा इति। तत्र तद् अंशावतार इत्यपि कथ्यते, पूर्णावतारः न इति। तत्र क्षत्रिय यदा यदा धर्मस्य ग्लानिः भवति तदा अवतारस्य तत् पुनः वदति गीताचार्यः, आत्मानं सृजामि इति वदति। तदनुगुणं तदा किम् आसीत्? क्षात्रधर्मस्य प्राबल्यं, क्षात्रशक्तेः दुरुपयोगः, तत् सीमातीतः, इट् क्रास्ड इट्स लिमिट्स. The Kshatriya class with weapons and power had begun to abuse their power, take whatever belonged to others by force and tyrannize people. So Parashurama corrected the cosmic equilibrium. एतद् बहु प्रमुखं कारणं भवति। धर्मस्य ग्लानिः, अभ्युत्थानं, एतत् सर्वं किमर्थं क्रियते? Just to maintain that cosmic equilibrium by destroying the Kshatriya warriors. And tadapi ekavaram na ekavimshavaram, 21 times. Tat katham iti kinchit katham vadami. Jamadagnehe ashramam माहिष्मतेः राजा कार्तवीर्यार्जुनः, तस्य सहस्रबाहुः इति सा उत्प्रेक्षा वा साक्षात् सहस्रबाहवः तस्य आसन् वा तद् अस्माकं लक्ष्यं न। सः तपसा तादृशं शक्तिं प्राप्तवान्, कार्तवीर्यार्जुनः इति राजा। सः जामदग्नेः आश्रमम् आगच्छति। सः अत्यन्त दर्पयुतः राजा। तत्र आश्रमे जमदग्नेः आश्रमे सुरधेनुः, सुरभिः, कामधेनुः इत्यपि अस्ति। यथा विश्वामित्रस्य कथायामपि शबला इति, तत्र कारणम् एवम् अस्ति। चातुर्वर्ण्याः सृष्टाः,
एकैकस्य वर्णस्य एकैकं कर्तव्यम् अस्ति। ब्राह्मणानां ब्रह्मज्ञानसम्पादनं, ब्रह्मज्ञान इत्युक्ते किम्? एकस्य all the four varnas they complement each other. किमपि उत्तमस्तरः एतद् नीचस्तरः किमपि तथा न, they are all interdependent and they are supporting each other. अतः अत्र आश्रमे धेनुः एतत् सर्वं कथम् इत्युक्ते तत् पुनः क्षत्रिय राजा राज्ञां कर्तव्यः, एतेषां ऋषिमुनीनां योगक्षेम तस्य विचारणं सर्वं तेषां कर्तव्यम्। अत्र जामदग्नेः आश्रमे सुरभिः इति सुरधेनुः अस्ति। कार्तवीर्यार्जुनः यदा जमदग्नेः आश्रमम् आगतवान् तत्र यथोचितं राजा महाराजः खलु, तस्य सत्कारं जमदग्निः कृतवान्। अनन्तरम् एतस्य दृष्टिः तत्रैव या धेनुः आसीत् तस्य उपरि पतिता। सः किं करोति? ऋषिं न पृच्छति। यदा ऋषिः अन्तः गतवान् किमपि कार्येण, एषः बलात् तां धेनुं स्वराज्यं नयति। इत्युक्ते तस्य मनसि का भावना अस्ति? अहं राजा, अहं यत्किमपि कर्तुम् अर्हः, कोऽपि मम प्रश्नं कोऽपि मां न पृच्छेत् इति तादृशी भावना अस्ति। जमदग्निः अत्यन्त चिन्तितः। परशुरामः आगच्छति, सः एतत् जानाति। परशुरामस्य कथां सविस्तरं न वदामि, केवलम् एतत् प्रसङ्गं वदामि, किमर्थं सः तथा जातः इति। अतः परशुरामः तत्र गत्वा कार्तवीर्यार्जुनेन सः अपि अत्यन्त पराक्रमी अस्ति, तेन सह युद्धं कृत्वा सः युद्धे मृतः सुरधेनुं पुनः आश्रमम् आनयति। अनन्तरं तस्य मनसि पिता वदति, एतत् पश्चात्तापः भवति, सः अतः तीर्थयात्रां गच्छतु इति पिता प्रेषयति। एषः गच्छति, रामः, परशुरामः इत्येव वदामि पुनः, यतः भ्रमः न भवेत् तत्र श्रीरामः अतः। एतन्मध्ये कार्तवीर्यार्जुनस्य पुत्राः आगत्य यदा ऋषिः तपसि मग्नः आसीत् तदा अत्यन्त क्रौर्येण दारुणतया तस्य हननम्, आश्रमवासीनां हननम्, आश्रमे सर्वत्र रक्तपातः सर्वम् एवं ध्वंसं कृत्वा गच्छन्ति। एषः परशुरामः आगत्य पश्यति, तस्य कारणं सर्वं सः जानाति। सः तदा एव तद्दिने एव निश्चयं करोति, प्रतिज्ञां करोति। हैहय राजः कार्तवीर्यार्जुनः हैहय वंशस्य राजा, अत्यन्त क्रूरी आसीत् सः। सर्वत्र तस्य एव सर्वे तस्य वचनमेव श्रोतव्यं तथा आसीत्। अतः सः एषः प्रतिज्ञां करोति परशुरामः, भूलोकं क्षत्रियरहितं करिष्यामि इति। तत्र किञ्चित् अतिशयोक्ति। पुनः अस्माकं मनसि प्रश्नः, अस्माकम् इत्युक्ते मम मनसि एव प्रश्नः आगच्छत्, यदि सः क्षत्रियनिर्मूलनं करोति तदा दशरथस्य वंशः आसीत्, जनकस्य वंशः आसीत्, तत् कथम् इति। तत्र सः 21 वारं भूप्रदक्षिणं कृत्वा क्षत्रियनाशं करोति इत्युक्ते प्रथमं हैहय वंशस्य, तत्र यः कोऽपि जन्म प्राप्नोति तत् बालानां न करोति, दुष्टराजानां हननं करोति। पुनः तादृश क्षात्रबलस्य दुरुपयोगः न भवेत् इत्येव तस्य लक्ष्यमासीत्। इदानीं तादृशः परशुरामः, प्रायः एतत् पर्याप्तम् इति मन्ये। इदानीं कस्मिन् घट्टे स्मः? विवाहः समाप्तः, दशरथः सपरिवारम्, इदानीं 4 पुत्राः, 4 पुत्रवध्वः, सर्वे रथारूढाः अयोध्यां प्रति गच्छन्तः। ते सर्वे प्रस्थिताः मिथिलातः। मार्गमध्ये तयोः मेलनं भार्गवरामेण भवति। तद् वाल्मीकिरामायणे अत्यन्त एतद् रोचकप्रसङ्गः अस्ति। बहु श्लोकाः सन्ति,
तत् सर्वं वक्तुं किञ्चित् न शक्यते, अतः किं करोमि, रघुवंशे अनन्तरं चम्पूरामायणे तयोः भार्गव राघवयोः मेलनं कथम् इति कालिदासः वर्णयति। तावुभावपि परस्परस्थितौ वर्धमानपरिहीनतेजसौ पश्यति स्म जनतादिनात्यये पार्वणौ शशिदिवाकराविव। इत्युक्ते तत्र एकस्मिन् पार्श्वे परशुरामः स्थितः अस्ति, तस्य आगमनेन एव तत् किं चण्डमारुतः यथा रथाः आगच्छन्ति स्म मार्गमध्ये सर्वत्र as if there was a wild storm, किमपि न दृष्टम्। अनन्तरम् एते ऋषयः तस्य कारणं ज्ञातवन्तः। ते वसिष्ठादयः रथाद् अवतीर्य बद्धाञ्जलिः, ते सर्वे एषः महाऋषिः महर्षिः परशुरामः, अतः तस्य प्रणामसूचकं बद्धाञ्जलिं कृत्वा रथात् अवतीर्य स्थितवन्तः। दशरथस्य तु अत्यन्त भीतिः, यतः सः परशुरामस्य विषये श्रुतवान् आसीत्, सः क्षत्रियद्वेषी इति। इदमिदानीं पुत्राणां विवाहः सम्पन्नः, का गतिः भवेत्, पुनः एषः किं वा कुर्यात्, अहं तु वृद्धः, मम जीवितविषये अहं न चिन्तयामि, किन्तु एते इदमिदानीं विवाहं कृत्वा ते युवकाः, अग्रे अयोध्यायाः सिंहासनम् एतैः एव निर्वहणीयं, किं वा करिष्यति एषः इति बहु चिन्ता भवति। एषः कालिदासः किम् इति वर्णयति, तावुभावपि परस्परस्थितौ अभिमुखौ स्थितौ कथम् इति वर्धमानपरिहीनतेजसौ। कविः तदा एव वर्णयितुम् इच्छति, एकस्य तेजः वर्धमानम् अस्ति, अन्यस्य हीयमानं परिहीयमानं किञ्चित् न्यून क्षीणायमानम् अस्ति। कथम् अस्ति, पश्यति स्म जनता, सर्वे जनाः ते पश्यन्ति स्म, दिनात्यये, दिनात्यये इत्युक्ते सायङ्कालसमये, पार्वणौ शशिदिवाकराविव, सायङ्कालसमये तदा किं भवति, इदानीं शुक्लपक्षः, शशिः किं चन्द्रस्य वर्धते कान्तिः, अत्र रामस्य शशिना भार्गवस्य भानुना, तदा सूर्यास्तः भवति, तथा तयोः मुखं तत् एषः वर्णयति, वर्धमानः श्रीरामः परिहीयमानः भार्गवः इति। अनन्तरं दशरथः प्रार्थयति, बहु दैन्येन प्रार्थयति, एवं मम पुत्रान् किमपि मा कुरु इति प्रार्थयति। तस्य वाक्यम् एषः न गणयति एव, सः राममुद्दिश्य, श्रीराममुद्दिश्य वदति परशुरामः, अहं भवतः विषये, तव विषये बहु श्रुतवान्, शिवधनुर्भङ्गं कृतवान् इति। इदानीं मम हस्ते, तस्य एकस्मिन् हस्ते परशुः आसीत्, वामभागे धनुः आसीत्, सः वदति, भवान् किम् अपूर्वम् अथवा आश्चर्यकरं कार्यं किमपि न कृतवान्, यतः तद्धनुः मञ्जूषायाम् आसीत्, कस्यापि हस्ते न आसीत्, शिथिलं जातम्, तस्य तादृशी शक्तिः नासीत्, तत्र किं महान् विषयः न, यदि भवान् निश्चयेन क्षत्रियः, क्षत्रबलम् अस्ति, तर्हि एतद्धनुः आरोपणं कुरु इति अधिकारवाण्या आदिशति। श्रीरामः अत्यन्तं विनीतः, सः जानाति एषः अत्यन्तगर्वितः, एतस्य गर्वभङ्गः करणीयः इत्येव पितुः अनुमतिं प्राप्य धनुरारोपणं करोति, अनन्तरं शरः योजयति। इदानीम् आरोपणम् अपि अभवत्, इदानीं शरप्रयोगः,
तदा सः पृच्छति, इदानीम् एषः शरः व्यर्थं न भवेत्, अतः लक्ष्यं किं, का गतिः, वेर् शुड् ऐ टार्गेट् दिस् आरो इति पृच्छति। तदा परशुरामः अवगच्छति एषः सामान्यः न, तस्य किं तप तप तपसः दृष्ट्या एषः विष्णोः अवतारः इत्येव सः अवगच्छति। अनन्तरं कारणं वदति, किमर्थं सः एवं कृतवान्, किमर्थं क्षत्रियद्वेषी जातः इति सर्वं कारणम् उक्त्वा सः वदति, मम स्वर्गादिकसुखे लोलुपता नास्ति एव, किन्तु अहम् अग्रे तपः पुनः महेन्द्रपर्वतं गत्वा तपः कर्तुम् इच्छामि, अतः यदि भवान् शरप्रयोगं कर्तुम् इच्छति, तद् मम एतत् यत् तपसा यत् 21 यत् मया कृतं तेन किं यत् किमपि पुनः पुनः मध्ये मध्ये तपः अपि आचरितवान् सः, तस्य स्वर्गादिकफलस्य एतत् लक्ष्यं कृत्वा प्रयोगं करोतु। सः अन्यदपि कृतवान्, यत् प्राप्तम् एवं क्षत्रियध्वंसेन तत् सर्वं कश्यपमुनये दत्तवान्। अनन्तरं कथा एतदपि अस्ति, सः तस्य परशुं समुद्रे क्षिप्तवान् गोकर्णक्षेत्रे, ततः प्रायः कन्याकुमारी पर्यन्तं the sea receded, it became a land, and तदेव परशुरामक्षेत्रम् इति इदानीं केरळप्रान्तः, तत्र केरळप्रान्ते 800 देवालयाः, शिवस्य मन्दिराणि परशुरामेण एव स्थापितानि इत्यपि कथा श्रूयते। परशुरामक्षेत्रम् इत्येव, तत्र बहु क्षारयुत भूमिः आसीत्, the land was not at all fertile, not used, it was not very suitable for any purpose. तदा एषः नागराजं वासुकिं प्रार्थयति, सः पुनः स्वस्य विषप्रभावेण तत् सर्वं तादृश अंशं सर्वं स्वीकृत्य तत् अत्यन्त समृद्धं क्षेत्रम् इति करोति इति कथा अस्ति। Even this Naga, worship of Nagas, maybe all these are पौराणिक कथाः, किन्तु पुराणकथानां केवलं वयं तत्र अस्माकं विश्वासः नास्ति इति तत्र निराकरणं कर्तुमपि न प्रभवामः। अस्तु, एवम् अस्ति कथा अत्र। अग्रिमचूर्णिकायां तत् किं कथं भङ्गं तस्य गर्वभङ्गं कृतवान् इति पश्यामः। अत्र एतत् प्रतिपदं पश्यामः। तदा तत्र भोजराजस्य श्लोकं वदामि। अस्तु, शतगुण कठिन परशुधर मुनिवर करधृत दुरवनमतम निज धनुराकर्षण प्रकाशित पारमेष्ठ्य। एकैकस्य पदस्य अर्थं वदामि। शतकोटि इति वज्रायुधस्य नाम, अत्र संख्या नाम न, शतकोटि इत्युक्ते इन्द्रस्य वज्रायुधम्। शतकोटेः इति तत्र विभक्तिम् इच्छति चेत्, शतकोटेः वज्रायुधस्य शतगुण, शतगुण इस् 100 times, शतम् इत्युक्ते संख्या, अत्र शतगुण 100 times कठिन, यत् वज्रायुध is supposed to be, it's proverbially the hardest and the heaviest weapon so far that is conceivable. Tasmadapi shataguna 100 times kathina ityukte dridham asit. Parashudhara Parashurama iti Munivarasya karadhrita haste yadudhritam Duravanama Tama ityukte Tama always talks about the superlative. Ativa Balavattamam Nijadhanuhu ityukte Vaishnava ityukte Swasya Namna Yat Prasiddham
वैष्णवधनुः निजधनुः आकर्षण इत्युक्ते गृहीत्वा तस्य आरोपणमपि कृतवान् आरोपणेन प्रकटीकृत पारमेष्ठ्य इत्युक्ते सर्वस्मात् एषः श्रेष्ठः इति यः दृढीकृतवान्। हे श्रीराम जय जय। परमेष्ठी इत्युक्ते परमे स्थाने तिष्ठति इति परमेष्ठी तस्य भावः पारमेष्ट्यः इत्युक्ते सुप्रीमेसी इति। So that bow, Parashurama's bow, that means incidentally that was a Vaishnava bow that was none other than Rama's earlier avatara, was wielded by you, proving your supremacy. Tadeva asya arthah. Punarekavaram mandam vadami. एतत् पठामि प्रथमं। परशुरामस्य हस्ते विद्यमानस्य वज्रायुधादपि शतगुणैः श्रेष्ठस्य वैष्णवधनुषः आरोपणं कृत्वा यः स्वस्य श्रेष्ठतां सर्वस्मात् परा इति दर्शितवान्। हे श्रीराम जय जय। Victory to you, O Lord Rama, who exhibited that you are the supreme being by stringing the Vaishnava bow in the hand of bow that was in the hand of Parashurama, which was 100 times harder than the Vajrayudha. Atra बालकाण्डस्य एतद् अन्तिमघट्टे एतद् भवति। अत्र किमर्थं वैशिष्ट्यपूर्णम् अस्ति इत्युक्ते पूर्वं सामान्यतः ताटकासंहारः जातः, तन्मध्ये अहल्या उद्धारः, सुबाहुमारीचयोः मध्ये मध्ये एवं राक्षसानां वधः भवति। किन्तु अत्र तु एषः महान् तपस्वी मुनिवरः श्रेष्ठमुनिः, तस्य हस्ते अत्यन्त वज्रायुधादपि शतगुणकठिन धनुः आसीत्। तस्य भञ्जनं कृतवान्, धनुर्भङ्गं कृतवान् इति रामस्य पराक्रमातिशयं वर्णयितुम् एवम् अस्ति। सर्वेषु रघुवंशकाव्येपि अस्ति, भोजस्य चम्पूरामायणे अपि अस्ति, वाल्मीकिरामायणे तु बहवः श्लोकाः अस्मिन् विषये अस्ति। तत्सर्वम् अत्यन्त संक्षिप्तरूपेण अत्र वेदान्तदेशिकैः उक्तमस्ति। तत् पुनरेकवारं वदामि। शतकोटि इत्युक्ते वज्रायुधः, शतकोटेः वज्रायुधस्य शतगुण शतगुण इत्येव शतगुणैः कठिन दृढं परशुधर मुनिविहित, परशुराम महर्षि श्रेष्ठ ऋषेः परशुरामस्य करधृत हस्ते धृतं, यत् हस्ते धृत इत्युक्ते एवं धनुः एवं हस्ते गृह्णाति, यद् हस्ते गृहीतं दुरवनमतम, तद् धनुः कथम् आसीत् इति दुरवनमतम, अत्यन्त बलवत्तरं निजधनुः आकर्षण। निजधनुः, निज इत्युक्ते संस्कृतभाषायां स्वस्य इति, स्वस्य इति पदस्य अर्थः अत्र वैष्णवधनुः, स्वस्य विष्णोः एव धनुः, विष्णोः अवतारः रामः, अतः निजधनुः वैष्णवधनुषः आकर्षण। आकर्षण इस् एक्चुअली टेकिंग and stringing it, अतः हस्ते गृहीत्वा तस्य आरोपणं कृत्वा प्रकाशित प्रकटित पारमेष्ठ्य, यत् सर्वस्मात् अत्यन्त श्रेष्ठः त्वम् इति यत् दृढीकृतवान्, तादृश श्रीराम जय जय। प्रायः अत्र संशयः नास्ति इति मन्ये। अग्रिमचूर्णिकां पश्यामः। बृहत् अस्ति तत्, किन्तु भीतिः मास्तु। अत्यन्त यदा अर्थः अवगम्यते तदा यदा वदन्ति चूर्णिकामेतां, तद् भवतां नेत्रयोः पुरतः
प्रथमं परशुरामस्य चित्रणं प्रथमं एकैकस्य इट गोes in different gradation तादृश परशुरामस्य गर्वभङ्गमपि कृतवते रामाय नमः तथा तस्य जयकारः पठामि एतत्तु निश्चयेन प्राणायामः एव अहल्योद्धारणं तदपि तथैव अस्ति एतदपि तथैव क्रतुहर शिखरि कन्दुक विहृत्युन्मुख जगदरुन्तुद जितहरि दन्ति दन्त दन्तुरोरोन्त दशवदन दमन कुशल दशशत भुज मुख नृपति कुल रुधिर झर भर भरित पृथुतर तटाक तर्पित पितृक भृगुपति सुगति विहति कर नत परुडिषु परिघ तद् रैप् इति आङ्ग्लभाषायां तद् बहु किं प्रसिद्धम् एतदस्ति तत्र किं कुर्वन्ति दीर्घ दीर्घ एवमेव ब्रेत्लेस् इति तस्य एव महान् कोलाहलः क्रियते तद् किमपि एवम् अर्थमपि भवेत् प्रायः अहं तद्विषये अधिकं न जानामि किन्तु तथा एव तद् किमपि एकं विषयम् अधिकृत्य तद्विषये पद समूहम् एवं वदन्ति तद् श्वासोच्छ्वासस्य कदाचित् एकस्मिन् एव श्वासे तस्य कथनं तद् अस्माकं संस्कृतकाव्येषु अपि अस्ति इति अत्यन्त अभिमानास्पदः विषयः तथा किमपि स्पर्धा नास्ति तत्र यदस्ति अत्र सर्वम् अस्ति इति न केवलम् एवम् उक्तवती पुनरेकवारं चूर्णिकां पठामि अनन्तरं मन्दं मन्दम् अर्थं वदामि क्रतुहर शिखरि कन्दुक विहृत्युन्मुख जगदरुन्तुद जितहरि दन्ति दन्त दन्तुरोरोन्त दशवदन दमन कुशल दशशत भुजमुख नृपति कुल रुधिर झर भर भरित पृथुतर तटाक तर्पित पितृक भृगुपति सुगति विहति कर नत परुडिषु परिघ इदानीं सामान्य अर्थः तात्पर्यार्थः हे राम त्वं परशुरामस्य गर्वभङ्गं कृत्वा तस्य कीर्तेः प्रतिभङ्गं वारितवान् जय जय अत्र किञ्चित् आङ्ग्लभाषया प्रथमं पठामि अनन्तरं सुलभं भवति so this is a lovely presentation in a gradation of formidability ityukte pratamam kaha veerah तस्मात् वीरतरः कः अनन्तरं वीरतमः कः इति so first it is क्रतुहर it talks about Shiva अत्र तादृशपदस्य एव उपयोगः किमर्थम् इत्युक्ते एकैकस्य पदस्यापि वीर्यातिशयः यज्यते each word is very rich in their that bravery or their heroic deed. So first is Shiva, Kratuhara Shikhari Kanduka. So it talks about Ravana. What a violent might had Shiva shown on destroying the sacrifice of Daksha Prajapati, who was his father-in-law, and then that Shiva's Kailasa hill was a trifle of a ball. It was like playing with a ball. So first is about Shiva, who was also called as Dakshadhvara Nashakaha. Then it that Shiva's mountain Kailasa, that Shiva's Kailasa was a trifle of a ball to be thrown away in a game by Ravana. First is Shiva. Then Ravana, who made the who made the abode of Shiva as his playground. That Ravana. Then he had quelled the Diggajas. And how was that Ravana? He had quelled the Diggajas. His physique was tough and undulating by reasons of his fights and adventures. Agrima Jita Hari Danti Danta Danturoronta Dashavadana. That's an adjective for Ravana. And then that Ravana was subdued by the 1,000-handed Kartavirya-Arjuna. That is Dashashata Bhuja Mukha Nripati. And then
the later and the clan of rulers, not only Dashashata Bhujamukha, Nripati Kula, that the whole clan of rulers were all assassinated down to 21 successive generations as a vengeance for Kartavirya having killed Jamadagni, the father of Parashurama, Brahmin. Till here, Pitrika, Bhrugupati. Bhrugupati is Bhargava, Parashurama. Parashurama was famed as performing oblations to mains in a tank that is called as Samanta Panchaka, and that Parashurama was subdued in a duel by Rama. So then we have to imagine how trifle like it would be killing Rama or waging a war with Rama. So we'll go in steps. प्रतिपदार्थं वदामि, मन्दं मन्दं गच्छामः. अस्तु, क्रतुहरः इत्युक्ते शिवः, दक्षाध्वरध्वंसी शिवः. शिवस्य शिखरी, शिखरी इत्युक्ते शिखराणि यस्य सन्ति इत्युक्ते पर्वतः. शिवस्य पर्वतः, पर्वतं. कन्दुक, कन्दुक इट इस् अ बाल्. कन्दुक इत्युक्ते क्रीडनकं, लैक् अ बाल्. कन्दुकं क्रीडनकम् इव विहृत्युन्मुख. विहृत्युन्मुख इत्युक्ते विहारे अथवा क्रीडायाम् उन्मुखः, उद्युक्तः. शिवस्य कैलासपर्वतम् एव कन्दुकम् अथवा क्रीडनकं कृत्वा क्रीडया प्रवृत्तः, क्रीडया यः उद्युक्तः. अनन्तरं तत् सः कथम् आसीत्? जगदरुन्तुद, जगतः लोककण्टकः आसीत् रावणः. अरुन्तुद इत्युक्ते जनानां मर्मपीडकः. मर्मपीडकः इत्युक्ते सर्वविधेषु तस्य हिंसाचारः अत्यन्त क्रौर्ययुतम् आसीत्. जगदरुन्तुद सः, all these till here, जगदरुन्तुद, जितहरिदन्ति, दन्त दन्तुरोरोन्त, दश दन्तुरोरोन्त. Till here, all these are the adjectives of Dashavadana. So actually it is not शिवस्य विषये. शिवः रावणस्य अपेक्षया न्यूनशक्तियुतः इति न. How he got the name Ravana itself comes here. When Ravana was trying to actually what happened, Ravanaha कुबेरस्य उपरि आक्रमणं कृत्वा तस्य पुष्पकविमानमपि अपहृत्य विमानम् अधिरुह्य तस्मिन् मार्गे आगच्छति स्म. कैलासगिरिं दृष्ट्वा अत्यन्त आश्चर्येण स्तम्भितः. He was very much he was dumbstruck at the beauty of Kailasa, and he was looking at that. Nandihitam parihasati, and he laughed at him, made fun of him. Tada roshat yeshah kim karoti, Kailasam eva aham Kailasam kridanakam karomi, I'll play with this Kailasa iti. Tatha kinchidevam hastam evam kritavan. Tada shivaha kim karoti, oho yeshah atyant shivabhaktah Ravanah, महान् शिवभक्तः. शिवः एव बहून् वरान् अपि दत्तवान्, किन्तु भक्तः यदा अत्यन्त गर्वितः दर्पयुतः भवति तदा तस्य शमनम् अथवा दण्डनं करणमेव. तदा शिवः किं करोति? केवलं पादाङ्गुष्ठेन, विद toe, one left foot toe, he just presses the Kailasa mountain, and Ravana is caught between Kailasa, like he's sandwiched. Tada atyantam uchchaihi saha shabdam karoti. Ravana iti tadarabhya tasya nama abhavat iti katha asti. Ravana means one who makes a tremendous noise. Ataha shivasya kimapi tatra shivam api jitavan iti nasti. Kintu shivasya kailasam eva ityukte, like in Hanuman story we come across Hanuman wishing for that wishing for the sun, thinking it to be a fruit. It doesn't mean Surya is less powerful, nothing like that.
what he wished for, what he aspired for is told here. That's all. क्रतुहर शिखरी इत्युक्ते शिवस्य कैलासपर्वतं कन्दुक इव क्रीडनकम् इव विहृत्युन्मुख यः क्रीडनकम् इव विहारे अथवा क्रीडायाम् उद्युक्तः जगदरुन्तुदः जगतः अथवा लोककण्टकः सः कथमासीत् जित हरिदन्ति सः इन्द्रस्य उपरि अपि समस्तान् सुरान् असुरान् सर्वान् सः पराजितवान् जित इत्युक्ते पराजित हरिदन्ति इन्द्रं पराजितवान् इत्युक्ते इन्द्रस्य ऐरावतमपि तत्र आगच्छति युद्धे हरिदन्ति हरि इति इन्द्रस्य हरि इति पदस्य प्रायः 21 अर्थाः सन्ति सिंहः अस्ति वानरः अस्ति कथं ज्ञायते इत्युक्ते प्रसङ्गानुवशात् तावदेव तत्र किमपि चिन्ता मास्तु हरि इत्युक्ते अत्र इन्द्रः हरिदन्ति इत्युक्ते ऐरावतस्य इन्द्रस्य दन्ति दन्तः तस्य भवति इति दन्ति इति गजस्य नाम हरिदन्ति इत्युक्ते ऐरावतस्य इन्द्रस्य ऐरावतस्य दन्त दन्त इत्युक्ते दन्तैः दन्तद्वयम् एव किन्तु अस्तु चिन्ता नास्ति बहुवचने स्थापयन्ति चेत् दन्तैः दन्तुरोरोन्त दन्तुर इत्युक्ते उन्नत अत्र उन्नतभागः उरोः अन्त तस्य वक्षस्थलं कथम् उरः इत्युक्ते वक्षस्थलम् उरोः अन्त probably the elephant Airavata with its tusks while fighting with Indra. Sometimes if you again you have to visualize all these things, that there is a great fight going on between Ravana and Indra is sitting on Airavata. Airavata is a huge elephant. Ravana, as he is fighting, though he wins the battle, the danta of Airavata, it pierced Ravana's body in Urasthala or Vakshasthala. It made a mark that has his chest has been marked by Airavata's danta. Tadrisha Dashavadanah Ravanaha Ravanasya astu etavat paryantam Ravanasya visheshanani. Saha kim kritavan Ravanaha सः एवमेव अत्यन्त दर्प राजः सः किं माहिष्मतिं गत्वा तत्र कार्तवीर्यार्जुनमपि परिहासं कृतवान् पूर्वं कदाचित् सः किं कृतवान् कार्तवीर्यार्जुनः पुनः महान् युद्धः जातः रावणेन सः किं कृतवान् तं स्वस्य राज्ये कारागृहे तं बन्धितवान् किं रावणं कार्तवीर्यार्जुनः रावणं स्वस्य कारागृहे बन्धितवान् दशवदन दमनकुशल इति दशशतभुजस्य विशेषणं दमनकुशल इत्युक्ते तस्य हिंसने रावणस्य हिंसने अपि निपुणः दशशतभुजः इत्युक्ते कार्तवीर्यार्जुनः सहस्रबाहुः इति ख्यातः कार्तवीर्यार्जुनः दशशतभुजमुख लैक् तथा तादृश सहस्र वीर्यार्जुन इति प्रसिद्धस्य केवलं तस्य न तस्य नृपतिकुल तस्य तथा तस्य कुलस्य वंशस्य एव रुधिरम् इत्युक्ते रक्त झरभर इत्युक्ते तस्य धारा प्रवाहः क्षत्रिय वधं यदा कृतवान् तदा तेषां रक्तपातः रक्तस्य धारा एव प्रवहत् रुधिरजरभर भरित तेन पूरित पृथुतर इत्युक्ते अतीव महान् इति पृथुतर तटाकेषु पञ्चसरेषु
सरोवरेषु स्यमन्त अथवा समन्त पंचकमिति पंच सरोवरेषु कार्तवीर्यार्जुनस्य तथा तद्वंशज राज्ञां वंशज महाराजानां रक्तधारया पूरितस्य तटाकेषु तर्पित पितृक किं कृतवान् तस्य पूर्वजाः पितुः तर्पणं कृतवान् सर्वेषां तत्र पितॄणां तर्पणं कृत्वा तर्पित पितृक इति तटाक पर्यन्तं तटाक अनन्तरं तर्पित पितृक एतत् सर्वं पश्यन्तु नृपतिकुल रुधिरझर भरभरित पृथुतर तटाक तर्पित पितृकः कः भृगुपतिः भार्गवः who did the final rites for his fathers and other ancestors तादृश भृगुपतिः भृगोः वंशजः भृगोत्पन्नः भार्गवः सः किं कृतवान् परशुरामस्य सुगति विहतिकर सः एतत्तु क्षत्रियकुलं विध्वंसितवान् किन्तु तेन किं जातं तस्य उत्तमवंशानां किमपि बाधकम् अभवत् यतः सः ब्राह्मणः अतः सुगति विहतिकर तस्य उत्तमलोकानां विहतिकर प्रतिबन्धकः आसीत् एषः गर्वः अतः किं कृतवान् श्रीरामः तस्य गर्वभङ्गमपि कृतवान् अनन्तरं नत परूडिषु परिघ नत इत्युक्ते बेण्ट् सः आरोपणं कृत्वा एतमपि अवनतं कृतवान् अवनत इत्युक्ते नम्रं कृतवान् परूडिषु इषु इत्युक्ते बाणः परुः इत्युक्ते धनुः it's very difficult to explain in English issue parigha is a latch actually argala like what we put a stop for that for his swargaloka phala he blocked that is the meaning by stringing that Vaishnava dhanu not only did he brought down Parashurama not only did he like shot an arrow but also brought down the pride of Parashurama. That is the meaning. Paruhu ityukte that bow will have the string will have so many knots and other things. Paru is grantayah. With that Ishu Pariga, with that bow, with that arrow, he put a check to Sugati Vihatikara. Whatever was stopping Parashurama from attaining a very good status, that he put a stop for that. Ityukte Agrima Kshatriya Kula Dvamsanam api sthagitavan. Tasya Sugati Vihatikara tasya garvaha eva tapasvinaha tasya प्रतिबन्धकः आसीत् तस्यापि स्थगनं कृतवान् अत्र किमपि अस्ति एकं पठितुम् इच्छामि स्म चम्पूरामायणे एवम् अस्ति युगपत् प्राप्तगुणयोः चाप भार्गव रामयोः रुजुता वक्रतां प्राप वक्रतापि तदार्जवम् a very beautiful subhashita very beautiful shloka yugapat prapta gunayoh guna is here guna is a shlesha yugapat is at once yugapat prapta gunayoh what Parashurama Sri Rama has done he lifted that bow strung that bow like he has tied a knot. So with that, Yugapat, Prapta Gunayoho. Guna is a thread. Even a rope is also called as Guna. And virtue is also called as a Guna. Attributes are also called as Guna. Saha Kim Kritavan Sri Ramaha. At the same time, simultaneously, Yesha Dhanuho Haste Grihitva Tasya Aropanam api Kritavan. That like that stringing the bow.
and chapa bhargavayoho. Atra how is he doing that for Bhargava? His gunas, that means he had darpa guna, that is also he has been that has also been controlled, putting a knot in the sense he has taken him also under his control. Etena kim kritavan rujuta vakratam prapa. Rujuta is straightforwardness or being very very upright. Rujuta is the bow. Rujuta vakratam prapa. Now as he bent, the bow bent down, and vakratapi tadarjavam. Vakrata ityukte atra gunaihi Parashuramaha yaha vakrata, that crookedness, it is not wickedness. Who had become very very arrogant, so he became straight. He is straight in the sense he became very very humble. Namraha jataha. Dhanoho yaha purvam rujuhu asit, straight asit. Tadidanim vakram abhavat, as he bent. This has to be just experienced. This I cannot explain further. If you want, I can explain this again. अथवा प्रश्नान् पश्यामः, यदि आवश्यकं तद् दृष्ट्वा अनन्तरं पुनरेकवारं प्रश्नाः सन्ति वा? प्रश्नः अस्ति चेत् पुनरेकवारं सर्वं वदामि इति तदेव which word? अस्तु, पुनरेकवारं वदामि, तदेव वरम् इति मन्ये. पुनः मन्दं मन्दं वदामि. क्रतुहर इति शिवः. क्रतु इत्युक्ते यज्ञ, दक्षयज्ञस्य विषये अस्ति. क्रतुहर इत्युक्ते दक्ष यज्ञनाशकः. क्रतुहर इति दक्षयज्ञनाशकः शिवः. शिवस्य शिखरि आवासस्थानभूत कैलासपर्वतं कन्दुक क्रीडनकम् इव विहृत्युन्मुख क्रीडनकम् इव कृत्वा यः क्रीडायाम् उद्यतः जगदरुन्तुदः लोककण्टकः आसीत्. जित हरिदन्ति दन्तदन्तुरोरोन्तः इत्युक्ते इन्द्रेण सह युद्धं कृत्वा तस्य ऐरावतस्य दन्तेन उरस्थले तस्य व्रणः यस्य आसीत् तादृश, अथवा तस्य लक्ष्म अंक, that mark was on his chest. तादृश दशवदन रावणस्य दमन कुशल, तादृश रावणस्य हिंसने अपि निपुणः दशशतभुज मुख नृपतिः कार्तवीर्यार्जुन अथवा सहस्रबाहुः इति प्रसिद्धः कार्तवीर्यार्जुन राजः. तथा तस्य कुल तस्य वंशस्य बहूनां हननेन तेषां रुधिरझर रक्त प्रवाहेण भरभरित अत्यंत संपूरित तेन भरित इत्युक्ते पूरित इत्येव, भरभरित पृथुतर, पृथु इत्युक्ते महान् महान् इति,
Prututara atyanta vishalam. Tatra Syamantapanchakam is the same place where Kurukshetra war happened later. पृथुतर इत्युक्ते पृथा इति कुन्त्याः नाम तत्रापि तथैव तस्याः देहस्य तद् गात्रं विशालम् आसीत् इति पृथुतर इत्युक्ते महान् महान्तः सरांसि तत्र तटाका सरोवरेषु तर्पितपितृका पितॄन् यः तर्पणं कृतवान् भृगुपतिः भार्गवः तस्य सुगतिविहतिकर तस्य स्वर्गलोकस्य अथवा उत्तम लोकानां प्रतिबन्ध विहतिकर प्रतिबन्धकाः so many like obstruction. Vihati is because of his garva, though he had done lot of tapas and earned a lot of punya, this garva and killing those kshatriyas was obstructing him from going into uttama lokas. That vihatikara pratibandhaka rupa vihatikara pratibandhakam nata parudishu parigha with the bow. Nata is bending, with the bow, with the bending of the bow, and with the issue parigha with he has bolted that उक्तवती खलु कथा कथन समये परशुरामः किं वदति एषः आप्शन् द्वयं ददाति भवतः गतिम् एव shall I stop your movement right now or shall I stop your Svargaloka phala? This is what Rama gives. Two options he gives. Tada Parashuramah vadati nana aham idanim तत्सर्वं न इच्छामि हिंसा कार्यं किमपि अहं पुनः महेन्द्र पर्वतं गत्वा मम तपः अनुवर्तितुम् इच्छामि अतः कृपया तथा न करोतु अनन्तरं स्वर्गलोलुपता अहं न इच्छामि तद् यदि भवान् भवतः शरस्य लक्ष्यं तत् करोति चेदपि तद् सा बाधा मां न पीडयिष्यति अतः तदेव करोतु इत्युक्ते हियर लिटरली यू शुड नॉट टेक दैट ही बोल्टेड परशुरामस स्वर्गलोका एंट्री दैट इज व्हाट इट सेज बट he aimed the arrow at Parashurama's punya phala. That means he subdued Parashurama. That is the meaning. The words have to be enjoyed as it is. With literally, if I tell, that is why I have provided earlier. I typed so much, then I thought it's all so silly and it doesn't give any this thing. So in different grades, how Rama conquered Parashurama, how Rama made Parashurama humble. And how was that Parashurama? He had killed 21 times. He went around the earth and he killed all the Kshatriyas, including Haihaya king Kartaviryaarjuna's Vamsha. He almost uprooted his complete clan. So, and with that, by killing them, what lot of bloodshed was there. With that, he filled 5 huge lakes. And so first is Rama. Rama has subdued Parashurama. Parashurama had killed Kartaviryaarjuna and all his people in his clan, all kings of his clan. And that Kartaviryaarjuna had defeated Ravana and imprisoned him in his prison. And that Ravana had fought with Indra's Airavata, and he was such a brave warrior with a lot of that Dashavadana Jitahari Danti Danta Danturoronta Dashavadana is. Each one is not an ordinary person here. Ekaikaha api ananya sadharanaha. So Ravana was such a warrior who was a Lokakantaka and who had fought with Indra's elephant, and even Diggajas, and all his chest was marked with the tusks of those elephants.
and he who had tried to uproot Kailasa, who made Kailasa as his toy, and that Kailasa was the abode of Lord Shiva, who once through his swasya amsham Rudra iti swasya Rudra namakam swamshena sahapi atyanta daksha yajna nashakaha asit atyanta bhikaraha asit. So it is like that. So ultimately it is bringing the atyanta parakrama guna of Rama. Through this you have to go backwards to enjoy this, how each one was defeated by the previous one. Tatha. Satyam. Both Churnikas are about Parashurama only. The previous Shatakoti Shataguna is about stringing his Shiva Vaishnava Dhanu. This is about making him humble by breaking his haughtiness. Kamsa iti padasya artha. न कंसः कथम् अत्र पृथा इत्युक्ते विशालम् इति पृथा इति कुन्त्याः नाम कुन्ती इति उक्तवती अहं कंस इति नास्ति न केवलम् आर् देर् एनी अदर् कनेक्षन्स् बिट्वीन् the avatars like in this incident. This is a Vishesha avatara where two avatars of Vishnu meet. Rama meets Parashurama. And even in Mahabharata, Parashurama comes. There also Krishna and Parashurama. Duravanama Tama. Duravanama Tama, how to split is, Tama usually refers to that superlative. Tara Tama. Tatha Duravanama. Avana is bending. Duravanama Tama. Very, very difficult. Atyanta balavattara iti. Pruthutara is I explained. Anything else? Being a Kshatriya Rama, does Rama Garvabhanga? Didn't get being a Kshatriya Rama, does Garvabhanga of the one who wants to destroy all the Kshatriyas? How is one subduing other? Aham uktavati. Atra Parashuramasya Amshavataraha iti asti. See, it is all Kim. God can be present in so many ways simultaneously in so many forms. Tadekam Parashuramas avatara samaptikalaha agataha asit. I told Parashurama is not a Purna avatara. So it is the mission accomplished. Therefore, atra kim tasya avatara samapti kalaha agataha asit sa anantaram sa uktoti chirajeevi iti anantaram tapaha karoti tatha idanim tasya avatarasya uddeshaha yaha asit tat puritam asit ataha prayaha Ramaha tatha kritavan. Parigha is literally the latch. Or earlier for doors there was a metal bar that used to. Now we have this modern latch. Earlier, if you have seen in like huge wooden doors, they used to have this the cross bar.
to lock those doors. That is actually pariga. So with that bow, with that arrow, he puts he blocks that entry. अन्यत् किमपि अस्ति अत्र कीर्तेः प्रतिभङ्गं वारितवान् इत्युक्ते Parashurama was a Brahmin. Now he has killed so many the Kshatriyas. That is not his Varna Dharma. So that was stopping him from good, from Punyas. So Pratibhangam, Kirtehe Pratibhangam means Tatha. Tasya Varnashrama Dharmasya Yat Badhakam Asi. This act, this deed of Parashurama was stopping him from getting good deeds, get good fruits. Jamadagnihi iti padasya arthaha Jamadagnehe putraha. Parashurama was the son of Jamadagni, therefore he is called as Jamadagnihi. Astu. Samapayamah. Prayah atra adya balakandah sampannah bhavishyati. Agrima kakshayam Ayodhyakandam arambam kurmah. कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमते वेंकटेशाय वेदांत गुरवे नमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। धन्यवादाः। शुभरात्रिः। 20 चूर्णिकाः सन्ति बालकाण्डे। प्रायः अग्रिम सोमवासराभ्यन्तरे सर्वैः बालकाण्डस्य कण्ठपाठः क्रियते। सर्वे बालकाण्डस्य कण्ठपाठं करिष्यन्ति इति मम विश्वासः। प्रतिदिनं they say by reading Balakanda so many benefits. See, फलश्रुति विषये किं वा वदामि, रामायणम् एव अत्यन्त पुण्यतमं काव्यम्। अतः तत् पठनेन महान् लाभः अस्ति एव। अतः बालकाण्डस्य कण्ठपाठं ये न कृतवन्तः कुर्वन्तु। अस्तु वा? धन्यवादाः। शुभरात्रि।